अथ श्रीब्रह्माण्डपुराणे भूतनाद उपाख्याने भूतनादगीतासु ब्रह्मलक्षणयोगो नाम प्रथमोऽध्यायः। श्रीभगवानुवाच जन्ममृत्यादिदुःखानां नाशनाय महीपते कर्मणां नाशनं मुख्यं तदुपायं निशम्यताम्। भक्षणेन विना राजन् क्षुण्णाशं तु यथा तथा कर्मनाशं विना जन्म नाशमिच्छति भूतले। कर्मजन्मनि संलीनं माधुर्यं सुगलो यथा लीयते चेद् यस्य चित्तं ब्रह्मण्यपि महामते तस्य कर्माणि नश्यन्ति विद्धि पार्थिवसत्तम। यः करोति च सत्कर्म निष्काममनसा विभो लोकानामुपकाराय तस्य कर्म भविष्यति। सूत उवाच भगवद्वचनं श्रुत्वा पप्रच्छ च पुनर्नृपः। राजोवाच ब्रह्मणो लक्षणं किं वा कथं तस्मिंश्च मानसं लीयते मार्गमद्येव वद वारिजलोचन। श्रीभगवानुवाच आदिमध्यान्तरहितं स्वयं ज्योतिः परात्परम् अव्ययं निर्गुणं राजन् कालदेशादिवर्जितं चिद्घनं नित्यमानन्दं तद्भिन्नं नास्ति वस्तुभो। असि तत्त्वमहं तच्चेत्याम्नाय परिकीर्तितः एकं तु ब्रह्म नान्यच्छेत् कथं नानात्वसम्भव। एवं चेत् शङ्कितोऽसि त्वं दृष्टान्तं च वदाम्यहम्। रुक्मेण निर्मितं चापि कङ्कणं किङ्कणीगणः अङ्गुलीयं नूपुरं च शृणुभूमिवलान्तक कङ्कणादीनि नामानि कल्पितानि जनैस्तदा पश्यन्ति चेत् सूक्ष्मबुद्ध्या कङ्कणादिषु वै जनः। स्वर्णमेव च पश्यन्ति नान्यत्तु नरपालक द्रवं कृत्वापि पश्यन्ति तानि भूप तथाविधं प्रकल्प्यन्ते च नामानि तेषां च जनमण्डलैः। सुष्ठु तच्चिन्तयत्वं हि कार्यं कार्यविशारद तद्वद्भवति नानात्वं ब्रह्मणो मायया विभो। सूत उवाच तदा पप्रच्छ भूपालो मणिकण्ठं जगद्गुरुं। राजोवाच ब्रह्मैवेकं परं नूनं नान्यद्भवति किञ्चन इति त्वयेरितं देव माया चास्तीति च त्वया कथ्यते तो भवत्स्वामिन् पूर्वापरविरोधिना कथं भवन्ति विदुषाम् अद्वैतत्वे च सम्मतिः। कथं कुतः समुत्पन्ना सा माया सकलेश्वर तस्याः कथं च भवति संयोगो ब्रह्मणि प्रभो। भगवानुवाच आदिहीना ज्ञानपूर्णा माया कर्ममयी नृप शुद्धा घटति सा ब्रह्मण्यपि नो घटते ध्रुवम्। अनादित्वं च मायाया ब्रह्मणश्चापि वर्तते माया विनश्यति दृढं न हि ब्रह्म विनश्यति। तस्मादद्वैतसिद्धिश्च नृपते भवति प्रभो अद्वितीयं परं चैकं ब्रह्मेति धरणीपते सम्मतं तच्च सर्वैश्च वेदैश्च परिकीर्तितं ब्रह्मांशः सन्ति जीवाश्च दृश्यवस्तुनि च प्रभो। या बुद्धिरहमेवं च देहिनां हृदि वर्तते सा बुद्धिरस्ति सा माया तया हीनो न देहभृत्। सा विकारमयी माया वस्तुबुद्ध्यस्य नास्ति च अहं दुःखी सुखीत्येवं या हन्ता परिवर्तते। आदिहीना तु सा हन्ता मायेति परिकीर्तिता मम हस्तो मम सुतो ममाङ्घ्रिरिति वाक्यतः चिन्तितं चेत् सूक्ष्मतत्त्वं वस्तुनास्त्यहमित्यपि बोद्धुं त्वम् एव शक्नोषि सा मायेति च साम्प्रतम्। सा विकारमयी माया परे ब्रह्मणि निर्मले स्पृशन्त्यप्यस्वभावाच्च न स्पृशन्ति महीपते तत्प्रकारं तु वक्ष्यामि सावधानमना शृणु। निक्षिप्तं चेत् रागपुष्पम्
अच्छस्फाटिकभाजने भविष्यति च तत्पात्रं रागवच्छमहीपते पुष्पे समुद्धृते पात्रे रागो नास्ति हि भाजने सा माया घटते तद्वत् परे ब्रह्मणि पार्थिव एकस्मिन् अणुमात्रे तु बीजे वडतरोर्नृप कोडिशः सन्ति तरवो अव्यक्ताश्च यथा तथा मायायां कर्मबीजानि वर्तन्ते राजपुङ्गव सृष्टिकाले पञ्चभूतै युक्त्वा तानि च सत्वरं शरीराणो भविष्यन्ति कर्मवज्जीवसंयुताः इति श्रीब्रह्माण्डपुराणे भूतनाथोपाख्याने श्रीभूतनाथगीतासु ब्रह्मलक्षणयोगो नाम प्रथमोऽध्यायः। अथ